अदितिं च दितिं दीप्ताम् अदितिं च दितिं दीप्ताम् अदितिं च दितिं दीप्ताम् वसुधां वसुधारिणीं वसुधां वसुधारिणीं वसुधां वसुधारिणीं नमामि कमलां कान्तां नमामि कमलां कान्तां नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवां क्षमां क्षीरोदसम्भवां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां वृद्धिम् अनुग्रहपरां वृद्धिम् अनुग्रहपरां वृद्धिम् अनघां हरिवल्लभाम् अनघां हरिवल्लभाम् अनघां हरिवल्लभाम् अशोकाममृतां दीप्ताम् अशोकाममृतां दीप्ताम् अशोकाममृतां दीप्ताम् लोकशोकविनाशिनीं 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 नमामि धर्मनिलयां नमामि धर्मनिलयां नमामि धर्मनिलयां करुणां लोकमातरम् करुणां लोकमातरं करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्मप्रियां पद्महस्तां पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्माक्षीं पद्मसुन्दरीं पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मोद्भवां पद्ममुखीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्मनाभप्रियां रमां पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्ममालाधरां देवीं पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पद्मिनीं पद्मगन्धिनीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां पुण्यगन्धां सुप्रसन्नां पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां प्रसादाभिमुखीं प्रभां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां नमामि चन्द्रवदनां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चन्द्रां चन्द्रसहोदरीं चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां चतुर्भुजां चन्द्ररूपां चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलां इन्दिरां इन्दुशीतलां इन्दिरां इन्दुशीतलां आह्लादजननीं पुष्टिम् आह्लादजननीं पुष्टिं आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं शिवां शिवकरीं सतीं शिवां शिवकरीं सतीं विमलां विश्वजननीं विमलां विश्वजननीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं दृष्टिं दारिद्र्यनाशिनीं दृष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां प्रीतिपुष्करिणीं शान्तां प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं शुक्लमाल्याम्बरां श्रियं शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां भास्करीं बिल्वनिलयां भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वरारोहां
यशस्विनी वरारोहां यशस्विनी वसुन्धराम् उदाराङ्गाम् वसुन्धराम् उदाराङ्गाम् वसुन्धराम् उदाराङ्गाम् हरिणीम् हेममालिनीम् हरिणीं हेममालिनीं हरिणीं हेममालिनीं धनधान्यकरीम् सिद्धिम् धनधान्यकरीं सिद्धिं धनधान्यकरीं सिद्धिं स्त्रैणसौम्याम् शुभप्रदाम् स्त्रैणसौम्यां शुभप्रदां स्त्रैणसौम्यां शुभप्रदां नृपवेश्मगतानन्दाम् नृपवेश्मगदानन्दा नृपवेश्मगदानन्दा वरलक्ष्मीम् वसुप्रदाम् वरलक्ष्मीं वसुप्रदां वरलक्ष्मीं वसुप्रदां शुभाम् हिरण्यप्राकाराम् शुभां हिरण्यप्राकारां शुभां हिरण्यप्राकारां समुद्रतनयाम् जयाम् समुद्रतनयां जयां समुद्रतनयां जयां नमामि मङ्गलाम् देवीम् नमामि मङ्गलां देवीं नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुवक्षस्थलस्थितां विष्णुवक्षस्थलस्थितां विष्णुपत्नीम् प्रसन्नाक्षीम् विष्णुपत्नीं प्रसन्नाक्षीं विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् नारायणसमाश्रितां नारायणसमाश्रितां दारिद्र्यध्वंसिनीम् देवीम् दारिद्र्यध्वंसिनीं देवीं दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम् सर्वोपद्रववारिणीं सर्वोपद्रववारिणीं नवदुर्गाम् महाकाळीम् नवदुर्गां महाकालीं नवदुर्गां महाकालीं ब्रह्म विष्णु शिवात्मिकाम् ब्रह्म विष्णु शिवात्मिकां ब्रह्म विष्णु शिवात्मिकां त्रिकालज्ञानसम्पन्नाम् त्रिकालज्ञानसम्पन्नां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीम् नमामि भुवनेश्वरीं नमामि भुवनेश्वरीं लक्ष्मीम् क्षीरसमुद्रराजतनयाम् लक्ष्मीं क्षीरसमुद्रराजतनयां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् श्रीरङ्गधामेश्वरीं श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनिताम् दासीभूतसमस्तदेववनितां दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् लोकैकदीपाङ्कुरां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव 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 ब्रह्मेन्द्रगङ्गाधराम् ब्रह्मेन्द्रगङ्गाधरां ब्रह्मेन्द्रगङ्गाधरां त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् वन्दे मुकुन्दप्रियां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी मातर्नमामि कमले कमलायताक्षी मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः श्रीविष्णुहृत्कमलवासिनि विश्वमातः श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी क्षीरोदजे कमलकोमलगर्भगौरी
क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये लक्ष्मी प्रसीद सततं नमतां शरण्ये लक्ष्मी प्रसीद सततं नमतां शरण्ये फलश्रुति त्रिकालं यो जपेद् विद्वान् त्रिकालं यो जपेद् विद्वान् त्रिकालं यो जपेद् विद्वान् षण्मासं विजितेन्द्रियः षण्मासं विजितेन्द्रियः षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा दारिद्र्यध्वंसनं कृत्वा दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत्ययत्नतः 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 देवी नाम सहस्रेषु देवी नाम सहस्रेषु देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं पुण्यमष्टोत्तरं शतं पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति येन श्रियमवाप्नोति येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः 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 भृगुवारे शतं धीमान् भृगुवारे शतं धीमान् भृगुवारे शतं धीमान् पठेद्वत्सरमात्रकम् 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 अष्टैश्वर्यमवाप्नोति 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 कुबेर इव भूतले कुबेरैव भूतले कुबेरैव भूतले दारिद्र्यमोचनं नाम दारिद्र्यमोचनं नाम दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतम् स्तोत्रमम्बा परं शतं स्तोत्रमम्बा परं शतम् येन श्रियमवाप्नोति येन श्रियमवाप्नोति येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः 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 भुक्त्वा तु विपुलान् भोगान् भुक्त्वा तु विपुलान् भोगान् भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात् अन्ते सायुज्यमाप्नुयात् अन्ते सायुज्यमाप्नुयात् प्रातः काले पठेन्नित्यम् प्रातः काले पठेन् नित्यम् प्रातः काले पठेन् नित्यम् सर्वदुःखोपशान्तये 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 पठंस्तु चिन्तयेत् देवीम् पठंस्तु चिन्तयेत् देवीम् पठंस्तु चिन्तयेत् देवीम् सर्वाभरणभूषिताम् सर्वाभरणभूषिता सर्वाभरणभूषिता इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।